चतुर्दशोऽध्यायः। अथ चतुर्दशोऽध्यायः। गुणत्रयविभागयोगः। गुणत्रयविभागयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। परम् भूयः प्रवक्ष्यामि। परम् भूयः प्रवक्ष्यामि। ज्ञानानाम् ज्ञानमुत्तमम्। ज्ञानानाम् ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे। यज्ञात्वा मुनयः सर्वे। पराम् सिद्धिमितो गताः। पराम् सिद्धिमितो गताः। परम् भूयः प्रवक्ष्यामि ज्ञानानाम् ज्ञानमुत्तमम्। परम् भूयः प्रवक्ष्यामि ज्ञानानाम् ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे पराम् सिद्धिमितो गताः। यज्ञात्वा मुनयः सर्वे पराम् सिद्धिमितो गताः। परम् भूयः प्रवक्ष्यामि ज्ञानानाम् ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे पराम् सिद्धिमितो गताः। परम् भूयः प्रवक्ष्यामि ज्ञानानाम् ज्ञानमुत्तमम्। यज्ञात्वा मुनयः सर्वे पराम् सिद्धिमितो गताः। इदम् ज्ञानमुपाश्रित्य। इदम् ज्ञानमुपाश्रित्य। मम साधर्म्यमागताः। मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते। सर्गेऽपि नोपजायन्ते। प्रलयेन व्यथन्ति च। प्रलयेन व्यथन्ति च। इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गेऽपि नोपजायन्ते प्रलयेन व्यथन्ति च। मयोनिर्महद्ब्रह्मा। मम योनिर्महद्ब्रह्म। तस्मिन् गर्भम् दधाम्यहम्। तस्मिन् गर्भम् दधाम्यहम्। सम्भवः सर्वभूतानाम्। सम्भवः सर्वभूतानाम्। ततो भवति भारत। ततो भवति भारत। मम योनिर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम्। मम योनिर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम्। सम्भवः सर्वभूतानाम् ततो भवति भारत। सम्भवः सर्वभूतानाम् ततो भवति भारत। मम योनिर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम्। सम्भवः सर्वभूतानाम् ततो भवति भारत। मम योनिर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम्। सम्भवः सर्वभूतानाम् ततो भवति भारत। सर्वयोनिषु कौन्तेय। सर्वयोनिषु कौन्तेय। मूर्तयः सम्भवन्ति याः। मूर्तयः सम्भवन्ति याः। तासाम् ब्रह्ममहद्योनिः। तासाम् ब्रह्ममहद्योनिः। अहम् बीजः
बीजप्रदः पिता अहं बीजप्रदः पिता सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासाम् ब्रह्ममहद्योनिरहं बीजप्रदः पिता तासाम् ब्रह्ममहद्योनिरहं बीजं प्रदः पिता सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासाम् ब्रह्ममहद्योनिरहं बीजप्रदः पिता सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासाम् ब्रह्ममहद्योनिरहं बीजप्रदः पिता सत्त्वं रजस्तम इति सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो निबध्नन्ति महाबाहो देहे देहिनमव्ययम् देहे देहिनमव्ययम् सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् निबध्नन्ति महाबाहो देहे देहिनमव्ययम् सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ ज्ञानसङ्गेन चानघ तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन च नघ तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघ रजो रागात्मकं विद्धि रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् कर्मसङ्गेन लेहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवम्
तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् त्वज्ञानजं विद्धि तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिः प्रमादालस्य निद्राभिः तन्निबध्नाति भारत तन्निबध्नाति भारत तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत तमस्त्वज्ञानजं विद्धि मोहनं सर्वदेहिनाम् प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्वं सुखे संजयति सत्वं सुखे संजयति रजः कर्मणि भारत रजः कर्मणि भारत ज्ञानमावृत्य तु तमः ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत प्रमादे संजयत्युत सत्वं सुखे संजयति रजः कर्मणि भारत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत सत्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय रजस्तमश्चाभिभूय सत्वं भवति भारत सत्वं भवति भारत रजः सत्वं तमश्चैव रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा तमः सत्वं रजस्तथा रजस्तमश्चाभिभूय सत्वं भवति भारत रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा रजस्तमश्चाभिभूय सत्वं भवति भारत रजः सत्वं तमश्चैव तमः सत्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते प्रकाश उपजायते ज्ञानै यदा तदा विद्यात् ज्ञानै यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत ज्ञानै यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते
ज्ञानै यदा तदा विद्याद् विवृद्धं सत्त्वमिच्युत सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्याद् विवृद्धं सत्त्वमिच्युत लोभः प्रवृत्तिरारम्भः लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा कर्मणामशमस्पृहा रजस्येतानि जायन्ते रजस्येतानि जायन्ते विवृद्धे भरतर्षभ विवृद्धे भरतर्षभ लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ रजस्येतानि जायन्ते विवृद्धे भरतर्षभ लोभः प्रवृत्तिरारम्भः कर्मणामशमः स्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च प्रमादो मोह एव च तमस्येतानि जायन्ते तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन विवृद्धे कुरु नन्दन अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते अमलान् प्रतिपद्यते यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमविदान् लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि तथा प्रलीनस्तमसि मूढयोनिषु जायते मूढयोनिषु जायते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते
तथा प्रलीनस्तमसि मूढयोनिषु जायते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखम् रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् अज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलम् रजसस्तु फलं दुःखमज्ञानं तमसः फलम् सत्त्वात् सञ्जायते ज्ञानम् सत्त्वात् सञ्जायते ज्ञानम् रजसो लोभ एव च रजसो लोभ एव च प्रमादमोहौ तमसो प्रमादमोहौ तमसो भवतो ज्ञानमेव च भवतो ज्ञानमेव च सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः अधो गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारम् नान्यं गुणेभ्यः कर्तारम् यदा द्रष्टानुपश्यति यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति मद्भावं सोऽधिगच्छति
नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति नान्यं गुणेभ्यः कर्तारं यदा द्रष्टानुपश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते विमुक्तोऽमृतमश्नुते गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तो मृतमश्नुते जन्म मृत्युजरा दुःखैर्विमुक्तोऽमृतमश्नुते गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तोऽमृतमश्नुते गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैर्विमुक्तोऽमृतमश्नुते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीगुणानेतान् कैर्लिङ्गैः स्त्रीगुणानेतान् अतीतो भवति प्रभो अतीतो भवति प्रभो किमाचारः कथञ्चैताम् किमाचारः कथं चैताम् स्त्रीन् गुणानतिवर्तते स्त्रीन् गुणानतिवर्तते कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथञ्चैताम् स्त्रीन् गुणानतिवर्तते किमाचारः कथं चैत्रान् स्त्रीगुणानतिवर्तते कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथञ्चैताम् स्त्रीन् गुणानतिवर्तते कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीगुणानतिवर्तते श्रीभगवानुवाच श्रीभगवानुवाच प्रकाशम् च प्रवृत्तिम् च प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति न निवृत्तानि काङ्क्षति प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति
प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति दासीनवदासीनो उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते योऽवतिष्ठति नेङ्गते उदासीनवदासीनो गुणैर्यो न विचाल्यते उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः तुल्यनिन्दात्मसंस्तुतिः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी सर्वारम्भपरित्यागी गुणातीतः स उच्यते गुणातीतः स उच्यते मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः मानापमानयोस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते सर्वारम्भपरित्यागी गुणातीतः स उच्यते मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्चयोऽप्यभिचारेण माञ्चयोऽप्यभिचारेण भक्तियोगेन सेवते भक्तियोगेन सेवते सगुणान् समतीत्यैतान् सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मभूयाय कल्पते
मां च यो व्यभिचारेण भक्तियोगेन सेवते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते मां च यो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाहममृतस्याव्ययस्य च ब्रह्मणो हि प्रतिष्ठाहममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाहममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाहममृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः